येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं श्रौत्रावन्ति च तोष्णीमानन्दगणाय वयं ह्यः गतवर्गे प्रे दृ स्तु स्रुवः इति सूत्रपर्यन्तं वयं पठितवन्तः। प्र उपसर्गपूर्वक दृ स्तु सृ एतेभ्यः धातुभ्यः अन्यप्रत्ययः भवति अकर्तरिभावे इति अस्माभिः पठितम्। अन्तिमदिवसस्य अन्तिमवर्गस्य विषयः तावत्पर्यन्तम् अभवत्। इदानीं वयम् अग्रे गच्छामः। अस्माकम् अग्रिमं सूत्रं एतावत्पर्यन्तं वयं दृष्टवन्तः। अग्रिमः नियमः तत्र अस्ति। अग्रिमं सूत्रं भवन्तः द्रष्टुं शक्नुवन्ति। निरभ्योः पूल्वोः इति अग्रिमं सूत्रं। निरभ्योः पूल्वोः इति अस्ति। पूल्वोः इत्युक्ते पू धातु अनन्तरं लू धातु। पूश्च लूश्च तयोः इतरेतरयोगद्वन्द्वः। पूल्वोः इति पू धातु अनन्तरं लू धातु एतयोः विषये प्रतिपादयति। निर अनन्तरम् अभि इति निरभ्योः इति अस्ति। निर च अभिश्च इति तत्र द्वन्द्वसमासः निरभि इति भवति। तस्य तयोः इति निरभ्योः इति भवति। सप्तमी द्विवचनं। सप्तमी द्विवचनमस्ति। तद् द्विपदं सूत्रं। पुल्वोः इत्यपि अस्ति। तत्र पुल्वोः इति पञ्चमी अस्ति। पञ्चमी अत्र पुल्वोः इति पञ्चमी अस्ति। वस्तुतः तत्र षष्ठी द्विवचनम् इति दत्तमस्ति। पञ्चमी भवति। ततः खञ्जप्रत्ययः भवति खलु। निर अभ्योः इति सप्तमी द्विवचनं। खञ्ज अनुवर्तते, कृत् इति अनुवर्तते। तदनन्तरं प्रत्ययः परश्च आद्युदात्तश्च इति तत्सर्वं यथापूर्वं तत्र अनुवृत्तिः भवति। सूत्रस्य अर्थः तु स्पष्टः। पू इति पूङ् पून्योः सामान्येन ग्रहणम् इति उक्तं। तत्र पू इति उक्तमस्ति। पू इत्युक्ते द्वयोः धातोः ग्रहणं करणीयम् इति तस्य आशयः। कयोः धातोः? पूङ् धातु अनन्तरं पूञ् धातु एतयोः द्वयोः ग्रहणं कर्तव्यम् इति। पूङ् धातु अपि अस्ति, पूञ् धातु अपि अस्ति। एतयोः द्वयोः ग्रहणार्थं पू इति तत्र दत्तमस्ति। अनन्तरं लूञ्छेदने इति द्वितीयः धातुः। एवं धातुत्रयं भवति अत्र। पू इति लू इति द्वयमेव दत्तमस्ति चेदपि पू इत्यनेन पू अनन्तरं पूञ् धातुः अपि स्वीकरणीयं, पूङ् इति धातुः अपि स्वीकरणीयम् इत्यर्थः। पूञ्पवने तद् वयं पश्यामः कस्मिन् कस्मिन्। तर्हि सूत्रार्थः एवं भवति। कर्तृभिन्नकारके भावे च भावार्थे च। कर्तृभिन्नकारके भावार्थे च किं भवति? निर उपसर्गपूर्वक निर तत्र एवं भवति। इदानीं क्रमशः भवति। तत्र क्रमशः भवति। निर उपसर्गपूर्वक पू धातु, अभि उपसर्गपूर्वक लू धातु इत्येताभ्यां तत्र किं भवति? खञ्ज प्रत्ययः भवति इत्याशयः। निरभ्योः पूल्वोः इति अर्थात् कर्तृभिन्ने कारके कारकार्थे गम्यमाने भावे गम्यमाने निर उपसर्गपूर्वक अथवा उपपदपूर्वक पू धातु अनन्तरं तत्र अभि उपसर्ग उपपदपूर्वक लू धातु एताभ्यां घञ् प्रत्ययः भवति इति तस्य आशयः।
यथासङ्ख्यम् उपसर्गसम्बन्धः इति उच्यते। तदेव अत्र दृश्यते, भवन्तः द्रष्टुं शक्नुवन्ति। यथासङ्ख्यम् उपसर्गसम्बन्धः, सङ्ख्यानुसारं यदा वयं किं संख्यासम्बन्धी अस्ति तत्र क्रमानुसारं तत् स्वीकरणीयं। यदा संख्योपदेशसमानाम् इति तत्र अस्ति खलु। निरभिपूर्वयोः पूल्वोः धात्वोः खञ्प्रत्ययः भवति इति सूत्रार्थः तत्र अस्ति। निरभिपूर्वयोः पूल्वोः धात्वोः खञ्प्रत्ययः भवति इति तस्य सूत्रस्य अर्थः। निर अभि अनयोः उपपतयोः खञ् इत्यर्थः इति बालमनोरमायाम् अस्ति। अपपवादः इति विषयः समानं, यः वयं चर्चितवन्तः। रुदोरप् इति सूत्रस्य अपवादः एषः इति। तद् पूर्वमपि अस्माभिः दृष्टमासीत्। रुदोरप् इति सूत्रस्य अपवादः एषः। तर्हि विषयः समानः एव अनुवर्तते। वयम् उदाहरणानि पश्यामः। निष्पूयते, निष्पूयते शूर्पादिभिः इति निष्पावः धान्यविशेषः इति अस्ति। तत्र निष्पूयते शूर्पादिभिः। शूर्पः इति भवन्तः जानन्ति। तत्र गृहे धान्यादिकं तद् सम्यक् एतत् शुद्धं कर्तुम् उपयुज्यते। तद् शूर्पादि द्वारा शुद्धं कृतं तत्र धान्यादिकम् इत्यर्थः। तदेव निष्पूयते निष्पावः धान्यविशेषः, अर्थात् स्वच्छः धान्यं, स्वच्छं धान्यम् इत्यर्थः। कथं स्वच्छं? शूर्पादिभिः स्वच्छं कृतम् इत्यर्थे, कृतस्वच्छं धान्यम् इत्यर्थे तत्र निष्पावः इति शब्दः भवति। निष्पावः इति शब्दः भवति। तत्र निर उपसर्गपूर्वक पूण्यधातुः अस्ति। निर उपसर्गपूर्वक निर उपसर्गपूर्वक पूण्यधातु। धातोः विषये तु वयं जानीमः। पूधातु पूण्यपवने इति अस्ति। पश्यामः। पू इति धातु तत्र पश्यतु। पूङ्पवने पूण्यपवने इति धातुद्वयम्। एकं तु भुवादिप्रकरणे अस्ति, अनन्तरम् एकं तु क्रियादिप्रकरणे पुनाति इति भवति। क्रादिगणे तु पुनाति इति भवति, भुवादिगणे तु पवते इति भवति। आत्मनेपदी रूपं भवति एवं। तर्हि पवते इत्यपि यदस्य पूङ्पवने इति स्वीकरोति तर्हि भुवादिगणे आत्मनेपदी अस्ति, अनुदात्तगीता आत्मनेपदं। पवते पवेते पवन्ते इति भवति। पवने इति पूण्य स्वीकरोति चेत् क्रियादिगणे अस्ति पुनाति इति भवति। तदपि दर्शयामि। तस्मादेवं रूपद्वयं तस्य अस्ति। एतद् भवन्तः पुनाति इति रूपं प्रसिद्धम् अस्ति। पुनाति पुनीतः पुनन्ति पुनाति इति उभयपदी अस्ति। स्वरितनीतः कर्तृभिप्राये क्रियाफले इति नित् अस्ति धातु, तस्मात् उभयपदी। पुनाति इत्यपि रूपं भवति, पुनीते इत्यपि रूपं। पुनासि पुनीतः पुनीत, पुनामि पुनीवः पुनीमः इति सिद्धरूपं भवति। तत्र एवमस्ति। निर उपसर्गपूर्वक अस्ति। निर उपसर्गपूर्वक पूधातु, तस्मात् खञ् प्रत्ययः खकारञकारयोः लोपे अप्रत्ययः निर पू अ इति भवति। निर पू अ इति स्थिते तत्र एतत् सर्वं यथा पूर्वं तत्र वृद्धिः भवति चेत् तत्र निर पौ इति भवति, पौ इति आ भवति। तदनन्तरम् औकारस्य स्थाने तत्र औकारस्य स्थाने आवादेशः भवति, तर्हि पाव अ पाव इति भवति। निरपाव इति भवति। एकं सूत्रमस्ति तत्र। तत्र निर इत्यस्य ख्रवसानुर्विसर्जनीयः इति विसर्गः भवति। तत्र निः इति भवति, विसर्गः भवति तत्र। तदनन्तरं निः पाव इति भवति, निः पाव इति भवति।
तदेकं सूत्रमस्ति इदुपधस्य च अप्रत्ययस्य इति एकं सूत्रं भवन्तः कदाचित् पठितवन्तः स्युः न जानामि। इदुपधस्य इदुदुबधस्य च अप्रत्ययस्य इति एकं सूत्रम्। अत्र विसर्गस्य स्थाने ककारे खकारे पकारे षकारादेशः भवति इत्यर्थः। इकारोपधस्य उकारोपधस्य प्रत्ययावयवभिन्नस्य विसर्गस्य स्थाने ककारे परे खकारे परे पकारे परे फकारे परे च षकारादेशः भवति इति सूत्रार्थः। सूत्रं कदाचित् न दृष्टं स्यात्, तेन कारणेन अहं दर्शितवान्। इकारोपधस्य उकारोपधस्य प्रत्ययावयवभिन्नस्य विसर्गस्य अत्र एवमस्ति नियमः। तर्हि अत्र प्रत्ययावयवः नास्ति, एषः तु प्रत्ययावयवः नास्ति, उपसर्गः अस्ति खलु। तर्हि प्रत्ययावयवभिन्नसकार विसर्गः अस्ति। तदनन्तरम् इ उपधायाम् अस्ति, विसर्गात् पूर्वम् इकारः अस्ति, इतुपधः इकारोपधः अस्ति, तदनन्तरं पकारः परे अस्ति। तर्हि अत्र विसर्गस्य स्थाने किं भवति? विसर्गस्य स्थाने षकारादेशः भवति चेत् तस्मात् पुनः प्रातिपदिकसंज्ञा प्रथमा एकवचने सुप्रत्ययः भवति। सुप्रत्ययस्य ऋत्वे विसर्गे च तत्र निष्पावः इति निष्पावः तद् पूङ्पवने इत्यपि भवतु, पूञ्जपवने इति भवतु, तत्र भेदः नास्ति, तत्र समानमेव भवति इत्यर्थः। इदानीं पश्यामः वयम् अग्रे निष्पावः इति तद् एकम् उदाहरणम्। अपरम् उदाहरणं तु सरलमस्ति, अभिलावः इति अस्ति। अभिलावः अभि उपसर्गपूर्वकमस्ति। अभि उपसर्गपूर्वक लूञ्यलवने इति धातुः अस्ति। लूञ्यलवने यदा यदा पू अस्ति तस्यैव समीपमस्ति, एतदपि लुनाति इति रूपं भवति। पश्यतु, लूञ्यच्छेदने इति लवनं छेदनं, लुनाति इति तत्र लुनाति लुनीतः लुनन्ति, लुनासि लुनीतः लुनतः उभयपदी अस्ति। लूञ्यच्छेदने क्रियादिगणे सामान्यतः बहवः धातवः उभयपदी धातवः भवन्ति। लुनासि लुनीतः लुनीथ, लुनामि लुनीवः लुनीमः इति भवति। तत्रापि अभि इति उपसर्गः, अपि इति उपसर्गपूर्वक लू धातु, तस्मात् खञ् प्रत्ययः अनुबन्धलोपे आ, अभि लु आ इति भवति। यथा पूर्वम् अत्रापि ऊकारस्य वृद्धिः भवति, अभि लौ आ इति भवति। अनन्तरम् आवादेशे अभि लाव इति भवति। तस्मात् सुप्रत्ययः भवति प्रातिपदिकसंज्ञा, स्वस्य ऋत्वे विसर्गे किं भवति? अभिलावः इति तत्र रूपं भवति। अभिलावः इति भवति। अभिलावः इति अभिपूर्वक लूञ्यच्छेदने इति लवनसम्बन्धी शब्दः, तत्र लवनं भवति। एतद् उभयत्र अपि लावः पावः इति वृद्धिः भवति। तत्तु उपसर्गपूर्वक धातोः एव भवति, अन्येषां धातूनां तु न भवति। यदा सामान्य शुद्धधातोः प्रयोगे तु न भवति इति दर्शयितुं निरभ्योः किम् इति उक्तमस्ति। तत्र तस्य यदि धातोः उपसर्गः धातोः नास्ति, तर्हि शुद्धधातुः अस्ति, तर्हि लवः पवः तत्र वृद्धिः न भवति, तत्र अप्पु प्रत्ययः भवति। पू अप्पु भवति, अप्पु भवति चेत् पू अ गुणः भवति, सार्वधातुकार्थधातुकयोः इति गुणः भवति। गुणः भवति चेत् पू पो भवति पव इति अवादेशः। पव लव इति एतत् सर्वं वयं पूर्वं दृष्टवन्तः इति कृत्वा तत्र विशिष्टविवरणस्य आवश्यकता नास्ति। कारणं प्रतिवारम् एतदेव भवति। यदि तत्र घञ्प्रत्ययः न भवति चेत् एक तु ऋतोरप्पु भवितुमर्हति, अन्यथा एरच् भवितुमर्हति। एतयोः सूत्रयोः कस्यचित् एकस्य सूत्रस्य प्रवृत्तिः भवति। कारणम् एतद् अग्रेपि
बहूनि सूत्राणि एवमेव अपवादार्थम् अपवादरूपेण अत्र भवति। तदनन्तरं पुनः वयम् अग्रे गच्छामः। उन्योर्ग्रह इति अग्रिमं सूत्रम्। उन्योर्ग्रह इति अस्ति। उन्योर्ग्रह उन्योर्ग्रहः इत्युक्ते तत्र एवमस्ति, उत् उत् इति उपसर्गः, उत् उपसर्गः, नि उपसर्गः, उत् नि इति अस्ति। उच्च निश्च तयोः इतरेतरयोगद्वन्द्वः। उत् च निश्च तयोः इतरेतरयोगद्वन्द्वः तत्र किं भवति? उन्नी इति भवति। उन्नी इति अस्ति तत्र उन्नी इत्यस्य एवम् अर्थः। तत्र पुनः उन्नी इति उन्नी इत्यस्य अर्थः तयोः इति उन्योः इति सप्तमी द्विवचनान्तं। ग्रह इति गृ धातोः इत्यर्थः। ग्रह इत्युक्ते गृ धातोः इत्यर्थः। गृ धातु पश्यतु भोः, गृ धातुः अस्ति, गृ धातुः अस्ति, गृ निकरणे इति। अत्र ह्रस्वः अस्ति, दीर्घः धातुः अस्ति, दर्शयामि। निकरणे पश्यतु, गृ निकरणे इति तुदादिगणे धातुः अस्ति। गिरति इत्यपि रूपमस्ति, गिलति इत्यपि रूपमस्ति। गृ निकरणे इति अस्ति। गिरतः गिरन्ति अथवा गिलति गिलतः गिलन्ति। स्वाळो टु स्वाळो इत्यर्थे तत्र अस्ति। तत्र एवमस्ति, वयं यदा उद्गारः इति शब्दस्य प्रयोगः अस्ति। उद्गारः यदा चेक इत्यादिकं वदति, उद्गारः भवति यदा वायुकोपः भवति इत्यादिकं भवति चेत् उद्गारः इत्युच्यते। तत्र उत्पूर्वक गृ निकरणे इति उद्गारः इति शब्दस्य प्रयोगः। तर्हि उत् अनन्तरं नि उपसर्गपूर्वक गृ धातोः कर्तृभिन्ने अर्थे कारके गम्यमाने अनन्तरं तत्र भावे च अर्थे खञ्जप्रत्ययः भवति इत्यर्थः। उद्गारः अनन्तरं निकारः इति शब्दद्वयं। कर्तृभिन्ने कारके अनन्तरं भावे च अर्थे तत्र किं भवति? उत् इत्यस्य उत् अनन्तरं नि उपसर्गपूर्वक उपपदेभ्यः उपपद नि अनन्तरं उत् अनन्तरं नि उपसर्गपूर्वक गृ धातोः खञ्जप्रत्ययः भवति इति सूत्रार्थः। समानमेव चलति। इतोपि अपि बहूनि सूत्राणि सन्ति एतद् खञ्जप्रत्ययविधायकम् अनन्तरं समानार्थे एव एवमेवं भाव तदपि पूर्वमेव उक्तमस्ति। तत् कृत्यल्युडो बहुलपर्यन्तम् एतत् चलति इति अस्माभिः उक्तं। किञ्चित् बहु दीर्घं प्रकरणमस्ति एतत्। एवम् एकैकम् अनन्तरं प्रतिपदविधिः अस्ति। एकैकं विषयं स्वीकृत्य आचार्यः वदति, एकैकस्थाने एवं प्रयोगः भवति इति अर्थः तस्य आशयः। एतदस्ति तत्र उन्योर्ग्रह इति अस्ति। उन्योर्ग्रह खञ् कृत् गृ शब्दे गृ निकरणे द्वयोरपि ग्रहणमस्ति अत्र इति एतस्य काशिकाकारः कथयति। किमस्ति? गृ शब्दे इति धातुः अस्ति, गृ निकरणे इति धातुः अस्ति। एतयोः द्वयोः अपि अत्र ग्रहणमस्ति गृ इत्यनेन। गृ शब्दे इति धातु अनन्तरं गृ निगरणे इति धातु। एतयोः द्वयोरपि ग्रहणम् अत्र भवति। उन्योरुपपतयोः गृ इत्येतस्मात् धातोः खञ् प्रत्ययः भवति इति सूत्रार्थः। उन्योः उपपतयोः इति। उन्योः उपपतयोः पश्यतु, उन्योः इति उत् अनन्तरं नि इति उपपदयोः गृ इत्येतस्मात् धातोः खञ् प्रत्ययः भवति भावार्थे। भावार्थे अथवा कर्तृभिन्ने कारके। अत्र भावार्थः अस्ति। एतत् सर्वं भावार्थे तत्र विधीयते। उद्गारः इति अस्ति। उद्गारः, उद्गारः यदा शब्दं करोति।
तत्र अस्ति उत्त उपसर्गपूर्वक गृ धातु अस्ति, गृ धातु अस्ति, उत्त उपसर्गपूर्वक गृ इति धातु, धातुवेन सह उत्त इति उपसर्गः पश्यामः कथं भवति इति। कथं भवति इति द्रष्टव्यं किमपि नास्ति, जानन्ति एव। उत्त अनन्तरं केवलम् एक सम्प्रदायः इति कृत्वा अहं वदन् अस्मि। उत्त गृ इति अस्ति, अनन्तरम् अ इति अस्ति। एवं स्थितिः अस्ति। उत्त इति उपसर्गः, अनन्तरं गृ इति धातु, अनन्तरम् अ इति प्रत्ययः, खञ्जप्रत्ययः गृ इति भवति। अत्रापि समानमेव भवति, ऋकारस्य वृद्धिः भवति। ऋकारस्य वृद्धिः भवति चेत् उत्त उत्त इति भवति, अनन्तरं वृद्धिः भवति चेत् ऋकारस्य उरण्डपरः इति भवति, तर्हि गार्, अनन्तरम् आ इति अभवत्। झलां जशोन्ते इति सन्धिसूत्रं स्मरतु। झलां जशोन्ते इति सन्धिनियमः, तदाधारेण तत्र जस्त्वं भवति तकारस्य, तकारस्य दत्तु जस्त्वं भवति चेत् उद इति भवति, गार् अनन्तरम् आ, तस् उद्गार इति जातम्। इदानीम् उद्गार इति अभवत्। तस्मात् सुप्रत्ययः प्रथम एकवचने उद्गारः इति रूपं भवति। उद्गारः, उद्गारः इति रूपम् एवं भवति। एवमेवम् उत् इत्यस्य स्थाने नि इति उपसर्गः क्रियते। नि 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 गृ आ इति भवति, निगारः इति भवति, निगारः इति भवति। विषयः समानमेव। अत्रापि प्रश्नः अस्ति, उत्त नि उपसर्गपूर्वक इति किमर्थं? तर्हि तत्रापि एवमेव अस्ति। यदि उत्त अनन्तरं नि उपसर्गः नास्ति, शुद्धधातुः अस्ति चेत् गरः इति रूपं भवति, गरः इति रूपं भवति। अत्र अप् प्रत्ययः भवति। गरः इत्यत्र ऋदोरप् इति अप् प्रत्ययः भवति इति भवता ज्ञातव्यं। ऋदोरप् इति अप् प्रत्ययः भवति। अप् प्रत्ययः भवति चेत् किं भवति? तत्र गरः इत्येव रूपं भवति, गारः इति न भवति। अप् प्रत्ययः भवति चेत् गरः इति सूत्रं ऋदोरप् इति सूत्रं भवति। तत्र उपसर्गरहितमस्ति चेत्, उपसर्गः अस्ति उपसर्गसहितमस्ति चेत् एवं भवति इति तत्र कथनस्य आशयः इति एतस्य विवरणमस्ति। एवं तत्र एतदुक्त्वा इदानीम् एतस्मिन् सूत्रे एतावदेव विवरणम् इति पर्याप्तम् इति अहं भावयामि। तदनन्तरं पुनः अग्रे वयं गच्छामः। अस्माकम् अग्रिमं सूत्रमस्ति कृधान्ये इति सूत्रम्। कृधान्ये, कृधातु, कृधातु अस्ति विक्षेपे, कृधातु अस्ति, कृधातोः एवमस्ति विक्षेपे इत्यर्थे, विक्षेपार्थे एवमेव कुत्रचित् विक्षिप्यते, विक्षेपे, विक्षेपे इति अर्थः भवति। विक्षेपे अर्थे कृ धातुः अस्ति, कृ इति भवन्तः तुदादिगणे एतत् पश्यन्तु। किरति, किरतः, किरन्ति, विकिरति इत्यादि प्रयोगं वयं तु जानीमः एव। विकीर्यते, विकरति इत्यादि रूपाणि वयं जानीमः। विकिरति, किरतः, किरन्ति, किरसि, किरथः, किरथ, किरामि, किरावः, किरामः इति कृ इति दीर्घान्तधातुः, दीर्घऋकारान्तधातुः अस्ति, दीर्घऋकारान्तधातुः। तस्मात् धान्ये अर्थे अर्थात् कर्तृभिन्नकारके एतत् सर्वम् अत्रापि यथापूर्वम् अनुवृत्तिः भवत्येव। सर्व अनुवृत्तयः यथापूर्वम् अत्र अस्ति कृधान्ये। अत्र केवलम् अर्थः भिन्नः अस्ति। कृधान्ये इति लुप्तविपष्टि षष्ट्या विवरणं यते इति उक्तं। कृ इत्येव दत्तमस्ति। कृ इत्यस्य आशयः कृ इत्येव अस्ति, लुप्तविभक्तिकम् इति उक्तम्। अत्र विभक्ति निर्देशः नास्ति, अर्थात् लुप्तविभक्तिः अस्ति इत्युक्ते षष्ठी अस्ति कृधातोः इत्यर्थः। धान्ये इति सप्तमी एकवचनं, धान्ये इति सप्तमी एकवचनं। तर्हि कर्तृभिन्नकारके अनन्तरं भावार्थे च तत्र किं भवति? पूर्वसूत्रात् तत्र उन्योः इति अनुवर्तते, उन्योः इति अनुवर्तते, अर्थात् उत् उपसर्गपूर्वक नि उपसर्गपूर्वक कृ धातोः इत्यर्थः। उत् उपसर्गपूर्वक
नि उपसर्गपूर्वक कृ धातोः इति तस्य आशयः। तस्मात् किं भवति, कृ धातोः विक्षेपे अर्थे तत्र किं भवति, कर्तृभिन्ने कारके परे कारके अर्थे अनन्तरं भावार्थे च उत्पूर्वक नि उपसर्गपूर्वक कृ धातोः खञ्जप्रत्ययः भवति धान्यविषये इत्यर्थः। यत्र धान्यः, धान्यस्य विक्षेपः यत्र यत्र फेक्ना धान्यं यत्र कुत्रापि एवं स्थापयति तद् तत्र तस्मिन् अर्थे, अर्थात तस्मिन् अर्थे उत्कारः इति प्रयोगः भवति। उत्कारः धान्यस्य उत्कारः विक्षेपः इत्यर्थः। भावार्थे अस्ति खलु, धान्यस्य उत्कारः इति फेङ्गनं तदस्ति। तत्र पश्य, तद्धान्यविषये एव अयं प्रयोगः भवति, तत्र अन्यत्र न भवति। यदा अन्यप्रयोगेषु तथा भवति, कारणं तत्र अस्ति, दत्तमस्ति, तत्र धान्ये इति शब्दस्य प्रयोगेण प्रयोजनं किमस्ति इति तत्र दत्तमस्ति, तदग्रे पश्यामः। तर्हि उत्तुपसर्गपूर्वक कृ धातु, उत्तुपसर्गपूर्वक कृ इत्यस्मात् धान्यविषयकात् पुण्योः खञ् स्यात् इति सूत्रार्थः अत्र। कथमस्ति, कृ इत्यस्मात् धान्यविषयकत्वात्, धान्यसम्बन्धी विषयात् पुण्योः उपसर्गपूर्वक कृ नि उपसर्गपूर्वक कृ धातोः खञ् स्यात् इत्यर्थः। कृ धान्ये इति अत्रापि एतदेव अस्ति, उन्योः इति अनुवर्तते। अनन्तरं कृ इत्येतस्मात् काशिका, कृ इत्येतस्मात् धातोः उन्योः उपपतयोः खञ् भवति, धान्यविषयः चेत् धात्वर्थः भवति। अत्रापि धान्यविषयः तत्रैव किञ्चित् भिन्नप्रकारेण सूत्रार्थः प्रतिपादितः। कृ इत्यस्मात् धातोः पुण्योः उपपतयोः खञ् प्रत्ययः भवति, धान्यविषयश्चेत् इति अस्ति। तत्र धात्वर्थो भवति, धान्यविषयः धात्वर्थः भवति चेत् तत्र अस्ति। उत्कारः इति अस्ति, तत्र एतद् वयं पश्यामः, उत्त उपसर्गपूर्वक अनन्तरं नि उपसर्गपूर्वक कृ धातु, उत्त उपसर्गपूर्वक अनन्तरं कृ उपसर्गपूर्वक अकारः इति भवति। तत्र एवं पूर्वं यदा पठितं तद्वदेव अत्रापि भवति। उत्त इति उपसर्गः, कृ तस्य वृद्धि अचोञिनिति, तदनन्तरं तत्र कार् इति भवति, उत्कार अभवत्, उत्कार इति भवति, उत्कार इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य ऋत्वे विसर्गे उत्कारः इति प्रयोगः भवति। एवमेव नि भवति चेत् किं भवति, नि भवति चेत् निकारः इति प्रयोगः भवति, निकारः इति प्रयोगः। अन्य सर्वं समानमस्ति, उत्कारः निकारः इति अस्ति। उत्कारः इत्यपि प्रयोगः अस्ति, उत्कारः निकारः धान्यस्य विक्षेप इत्यर्थः इति सिद्धान्तकौमुदी। उत्कारः निकारः धान्यस्य विक्षेप इत्यर्थः। तत्र एतावत् उक्तम्। उत्कारः अपि, उत्कार इति शब्दस्य व्युत्पत्ति, अनन्तरं निकार इति शब्दस्य व्युत्पत्ति, एतद्वयम् अस्माभिः दृष्टम् इदानीं तदनन्तरं पुनः तत्रापि एवमस्ति, धान्ये इति शब्दस्य प्रयोजनं किमस्ति इति पृष्टं। तर्हि अन्यार्थेषु प्रयुज्यते, तत्र तु न भवति। भिक्षोत्करः, यदा भिक्षा, यदि एवं भिक्षा यदा कोऽपि गच्छति, कोऽपि धान्यं कस्मै अपि किञ्चित् भिक्षां ददाति, एवं तत्र धनम् इत्यादिकं वयं क्षिपामः खलु, यदा यः कोऽपि भिक्षाटनं कर्तुम् उपविशति तस्य पुरतः इति क्षिपति, तदस्ति वस्तुतः तत्र उक्षेपः इति तस्य। तत्र भिक्षोत्करः इति, पुष्पनिकरः इति, तदेवं पुष्पाणाम् एवं विक्षेपः भवति इति। तत्र सर्वत्र धान्यविषयः नास्ति, एकत्र भिक्षा इति विषयः अस्ति,
अपरत्र पुष्पम् इति विषयः अस्ति। तर्हि तस्मात् तत्र किं न भवति, एषु प्रयोगेषु धान्यार्थः नास्ति। तत्र सूत्रे धान्यशब्दस्य प्रयोगेण तत्र किं भवति, अन्य अर्थेषु तन्न भवति। तस्मात् तत्र भिक्षा इत्यर्थे वा अनन्तरम् एतस्मिन् अर्थे वा, तस्य पुष्प इत्यर्थे वा तादृश भिन्नार्थे अर्थात् धान्येतरार्थेषु अयं प्रत्ययः न भवति, खञ्जप्रत्ययः न भवति। तर्हि कः प्रत्ययः भवति तदपि अस्माभिः द्रष्टव्यमस्ति। ऋतोरप् भवति, ऋतोरप् इति प्रत्ययः भवति। कररु अस्ति खलु, ऋतोरप् इति भवति। यदि उपसर्गः नास्ति चेत् अप् भवति। तर्हि कथं भवति, अप् भवति चेत् करः इत्येव प्रयोगः भवति। तदेव भिक्षोत्करः इति प्रयोगः तत्र दत्तः अस्ति। भिक्षोत्करः इति प्रयोगः भवति, एवं भवति प्रयोगः। तत्र करः इत्येव भवति, कारः इति न भवति। तत्र वृद्धिः नास्ति, गुणः भवति इत्यर्थः। वृद्धिः नास्ति, गुणः भवति इति आशयः। एतावदेव तस्मिन् विषये वक्तव्यमस्ति। समानविषयः इतोपि अग्रे अस्ति। यज्ञे समि स्तुवः इति अस्ति। यज्ञे समि स्तुवः इति अग्रिमं सूत्रम्। यज्ञे समि स्तुवः, यज्ञार्थे यज्ञसम्बन्धी विषये सम उपसर्गपूर्वक स्तु धातु, सम उपसर्गपूर्वक स्तु धातोः विषयः। तदेव समः यज्ञे समि स्तुवः इति सूत्रम्। यज्ञे समि स्तुवः, तत्र एवमस्ति। यज्ञे समि स्तुवः इत्यत्र किं भवति, एतत् अनुवृत्ति सर्वं यथापूर्वम्, अनुवृत्ति अधिकारः सर्वं यथापूर्वम्। यज्ञविषये प्रयोगे सम्पूर्वात् स्तौतेः खल्यप्रत्ययः भवति इत्यर्थः। संस्थावः छन्दोगानाम् इति उदाहरणं। संस्थावः छन्दोगानाम् इति तत्र संस्तुवः, तत्र संस्थावः सः एकदेशवाचकशब्दः अस्ति। एषः संस्थावः इति देशवाचकशब्दः। कः देशः सः, यदा भवतां सिद्धान्तकौमुदी पृष्ठे समेत्य स्तुवन्ति यस्मिन् देशे छन्दोगाः सः देशः संस्थावः। यदा छन्दोगाः इति ये छन्दोगाः भवन्ति, अर्थात् तत्र वेदमन्त्राणाम् उच्चारणं कुर्वन्ति, ये गायनं कुर्वन्ति, ते छन्दोगाः। छन्दोगाः यत्र समेत्य एकत्र आगत्य स्तुवन्ति यस्मिन् प्रदेशे, सः देशः संस्थावः इत्युच्यते। सः देशः संस्थावः। वेदस्य गानं कुर्वन्तः जनाः एकत्र आगत्य यत्र उपविश्य गायनं कुर्वन्ति, सः प्रदेशः संस्थावः इति। समेत्य स्तुवन्ति यस्मिन् देशे छन्दोगाः सः देशः संस्थावः इति देशवाचकशब्दः अस्ति संस्थावः इति। अस्तु, तर्हि अत्र अधिकरणार्थे भवति। अत्र अधिकरणार्थः अस्ति। अत्र भावार्थापेक्षया अधिकरणार्थः अस्ति। अत्र यज्ञः विषयः अस्ति, यज्ञः विषयः अस्ति। तर्हि तत्र ष्टुञ् धातु अस्ति, स्तुतौ इति। ष्टुञ् धातु एतदस्ति, मूलधातु ष्टुञ् अस्ति, परन्तु तत्र प्रयोगदशायां तु स्तौति इति स्तु भवति। कारण षकारस्य सकारः भवति, तत् षकारः सकारः भवति, टकारः टकारः भवति इति नियमः। तत्र निमित्तलोपे नैमित्तिकस्यापि लोपः, नैमित्तापाये नैमित्तिकस्यापि अपायः इति। अर्थात् कारणं ष्टु इति अस्ति। षकारः धात्वादेः शः सः भवति इति नियमः। प्रयोगे धातोः आदौ यः षकारः भवति तस्य सकारः भवति। यदि षकारः सकारः भवति टकारः तकारः भवति। तत्र अष्टुनाष्टुः इति नियमं, तस्य विपरीतं भवन्तः जानन्ति। निमित्तापाये नैमित्तिकस्यापि अपायः। तर्हि स्तवीति स्तौति इति, स्तौति स्तुतः स्तुवन्ति इति स्थितिरूपं भवति। सम उपसर्गपूर्वकः। सूत्रार्थः तु दृष्टः अस्माभिः।
सूत्रार्थस्य विवरणमपि कृतं मया। तत्र एवमस्ति पुण्यो एवं यज्ञे समी स्तुवः इति अस्ति। यज्ञविषये एतत् सर्वम् अस्माभिः विवृतं। समेत्य स्तुवन्ति यस्मिन् देशे छन्तोकाः इति सः देशः संस्थावः तदपि अभवत्। यज्ञे किम् इति संस्थवः इति। अन्यथा यज्ञे इति शब्दः नास्ति तत्र। तर्हि यज्ञभिन्ने अर्थे तु अयं खञ्जप्रत्ययः न भवति। तत्र तु किं भवति, तत्र तु संस्थवः इत्यत्र ऋतोरप् इति सूत्रेण अप्पु प्रत्ययः भवति। अप्पु प्रत्ययः भूत्वा तत्र संस्थवः इति भवति। संस्थावः इति अस्ति। संस्थावः तत्र सम उपसर्गपूर्वक स्तु धातोः खञ्जप्रत्ययः आ सर्वं समानं। सम अनन्तरं स्तौ भवति, सम अनन्तरं स्तौ भवति, वृद्धि भवति खलु। स्तौ भवति चेत् संस्थौ आ अनन्तरं मिलित्वा इदानीम् आवादेशः अनन्तरं मिलित्वा सं आ व इति भवति। संस्थाव इति भवति। तस्मात् सुप्रत्ययः पुनः संस्थावः इति संस्थावः इति प्रयोगः। तत्रापि विशेषतया एवं किमपि नास्ति। यज्ञे किमिति प्रश्नः तस्य उत्तरम् उक्तं। यदि यज्ञे इत्यर्थः नास्ति चेत् खञ्जप्रत्ययः न भवति। तत्र ऋतोरप् इति सूत्रेण अप् प्रत्ययः भवति। संस्थवः इति रूपं भवति। संस्थवः इति रूपं। परिचयः इत्यर्थः। संस्थवः इत्युक्ते परिचयः इत्यर्थः। संस्थवः परिचयः इत्यर्थः। एवं तस्य विवरणम्। इदानीं वयम् अग्रे गच्छामः। पुनः अग्रिमं सूत्रमस्ति प्रेस्रोयज्ञे इति अस्ति। प्रेस्रो अयज्ञे प्र उपसर्गपूर्वक इत्यर्थः। प्र उपसर्गपूर्वक इति तत्र तस्य आशयः। प्र उपसर्गपूर्वक तृञ् धातु, प्र उपसर्गपूर्वक ट्रञ् धातु, तदेव प्रेस्त्रो अयज्ञे इति तस्य पदच्छेदः। अयज्ञे इति छेदः। यदि कस्यापि एवं संशयः न भवति, कारण तत्र यज्ञे इति अस्ति वा अयज्ञे इति अस्ति वा इति आचार्यः अयज्ञे इति तत्र अवगमनाय अर्थात् स्पष्टतायै तत्र दत्तमस्ति। यः अध्ययनं करोति तस्य संशयः न भवेत्। तत्र किं न स्यात्, तत्र यज्ञे इति वा अयज्ञे इति वा इति संशयः न भवतु इति कृत्वा सिद्धान्तकौमुदीकारः अयज्ञे इति पदच्छेदं दर्शितवान्। यज्ञे इति प्रकृतत्वात्। किमर्थम् अत्र यज्ञे इति किमर्थं न भवति? यज्ञे इति आवश्यकं चेत् नवीनस्य शब्दस्य प्रयोगस्य आवश्यकता एव नासीत्। यज्ञे इति अस्ति चेत् पूर्वतनसूत्रात् यज्ञे समी इति सूत्रात् यज्ञे इति शब्दस्य अनुवृत्ति शक्या आसीत्, परन्तु आचार्यः अनुवृत्तिं न कृतवान्। तस्य आशयः अत्र अयज्ञे इत्येव तत्र प्रयोगः अस्ति इति ज्ञातव्यं। यज्ञे इति प्रकृतत्वात्। प्रस्तारः इति उदाहरणं। सूत्रार्थः प्र उपसर्गपूर्वक धातोः स्त्रीञ् धातु आच्छादने अर्थे अस्ति। स्त्रीञ् धातोः किं भवति? तत्र स्त्रीञ् धातोः खञ्जप्रत्ययः भवति चेत् प्रस्तारः इति रूपं भवति। प्रस्तारः प्रस्तारः इति अस्ति। स्त्रीञ् धातुः अस्ति खलु। अयज्ञे इति यज्ञभिन्ने अर्थे अस्ति। अत्र अयज्ञे इति विशेषतया तत्र चिन्तनीयमस्ति। कारणम् अयज्ञे इति कारणेन यत्र अयज्ञार्थः भवति तत्रैव अयं प्रयोगः भवति। यज्ञार्थः भवति चेत् तत्र तु न भवति। यज्ञार्थे तु किं पश्यतु, बर्हिषः प्रस्तरो मुष्टिविशेषः इति यज्ञसम्बन्धी विषयः। यज्ञविषये पूर्वसूत्रे यज्ञविषयः अस्ति चेत् तत्र खञ्जप्रत्ययः आसीत्। अत्र यज्ञविषयः नास्ति चेत् खञ्जप्रत्ययः भवति स्त्रीञ् धातोः इति एतयोः भेदः। तदस्माभिः ज्ञातव्यम् इत्यर्थः।
प्रे स्त्रो अयज्ञे इति सूत्रार्थं पश्यतु। स्त्रिञा आच्छादने अस्मात् धातोः प्रशब्दे उपपदे खञ् प्रत्ययः भवति न चेत् यज्ञविषयः प्रयोगो भवति। न चेत् यज्ञविषयः अर्थात् अयज्ञे इति अस्ति खलु। अयज्ञे इति तत्र दत्तमस्ति, तदर्थमेव एतदुक्तम्। अयज्ञे इत्यस्य न यज्ञविषयः नो चेत्, यज्ञविषयः नो चेत् इति तत्र उक्तम्। स्पष्टता अस्ति। प्रस्तारः इति उदाहरणमस्ति। प्रस्तारः, शङ्खप्रस्तारः इति अस्ति, तत्र एकम् उदाहरणं दत्तमस्ति। शङ्खस्य प्रस्तारः, शङ्खप्रस्तारः इति आच्छादनम् इत्यर्थः। आच्छादने इति प्राउपसर्गपूर्वक तृञ्धातु स्त्र इति अस्ति। एकक्षणम्। तृ धातु अस्ति खलु, स्त्रीणि मुद्रणं किञ्चित् कष्टं। स्त्रिः इति तत्र किमस्तु अस्तु, यदा मुद्रणस्यापि आवश्यकता नास्ति, भवन्तः जानन्ति स्त्र इति। यदा यदा वयं स्तु कृतवन्तः स्तार इति भवति, स्तार इति भवति। तदा तत्र प्र उपसर्ग अस्ति, प्र अनन्तरं तृ इति भवति। वस्तुतः मम तत्र हृकारस्य दीर्घमुद्रणार्थं मम हस्ते तत् फ़ॉण्ट् समस्या अस्ति इति भवन्तः जानन्तु। एतत् दीर्घ इत्येव, दीर्घग्रहणं करणीयमत्र। तत् फ़ॉण्ट् अहम् इदानीं पर्यन्तं न शिक्षितवान्, तत् कुतः भवति इति अहं न जानामि। प्र अनन्तरं स्तार् अनन्तरं प्र अनन्तरं स्त्र, स्तार् इति भवति, स्तार इति भवति, प्रस्तार इति भवति। प्रस्तार इति भवति, अनन्तरं सुप्रत्ययरुत्ते विसर्गे प्रस्तारः इति रूपं भवति। तत्र अन्यथा तु प्रस्तरः इति भवति। यदि यज्ञविषयः अस्ति प्रस्तरः इति भवति। यज्ञविषयः प्रस्तरः इति, बर्हिषः प्रस्तरः, मुष्टिविशेषः इति प्रस्तरः इति समानं सेम् चलति। इतोपि अग्रे तदेव अस्ति। प्रथने वावशब्दे इति अस्ति। प्रथने वावशब्दे, प्रथने वावशब्दे इति तत्र वि उपसर्गपूर्वात् तृणातेः खञ् स्यात् अशब्दविषये प्रथने इति अस्ति। न शब्दः अशब्दः तस्मिन् इति अशब्दे इति अस्ति। न शब्दः अशब्दः तस्मिन् इति अशब्दे इति नैतत्पुरुषः। प्रथने इति सप्तम्यन्तं तौ। वौ इति विशब्दस्य सप्तम्यन्तं रूपं वौ इति। वौ अशब्दे वावशब्दे, वौ इति वौ अशब्दे। तत्र एजोयवायावः इति आवादेशः, तस्मात् वावशब्दे इति सन्ति। वावशब्दे इत्युक्ते वौ अशब्दे इति अस्ति। वौ अशब्दे कर्तृभिन्ने कारके भावार्थे च वि उपसर्गपूर्वक तृञ् धातोः खञ् प्रत्ययः भवति। प्रथनार्थे विस्तारः, प्रथनं नाम विस्तारः, विस्तारार्थे गम्यमाने इत्यर्थः। प्रथनं नाम विस्तारः, विस्तारार्थे गम्यमाने। वि पूर्वात् तृणातेः किं भवति, खञ् स्यात् अशब्दविषये प्रथने। तत्र शब्दविषयः न स्यात्। धातोः शब्दविषयः अत्र न, शब्दस्य विषयः न स्यात्। यथा उदाहरणं पटस्य विस्तारः, पटस्य विस्तारः इति पटस्य विस्तारः। परन्तु यदा भवन्तः पटस्य प्रथने किमस्ति इति तद् एतदेव उक्तं। पटस्य विस्तारः, पटविस्तारः इति अस्ति। प्रथनं विस्तारः अर्थः भवति। यदा यदि तत्र यदि सः अर्थः नास्ति, विस्तारः इति अर्थः नास्ति,
तर्हि तृणविस्तरः इति भवति, विस्तरः इति भवति, तत्र तृणसमूहः इत्यर्थः। अत्र विस्तारः इत्युक्ते एवं भवति विस्तारणं, पटस्य विस्तारणं, पटविस्तारणं। यदा भवन्तः किञ्चित् टेक्स्टैल् इत्यादिकं गच्छति इति चिन्तयतु, एका शाटिकाम् इत्यादिकं स्वीकरोति, तर्हि सः पटविस्तारं करोति, सः तद् निष्कास्य एवं विस्तारयति, सः भिन्नः एकः विषयः। परन्तु अत्र तृणविस्तरः इत्यत्र किं नास्ति, तृणविस्तरः इति सः अर्थः नास्ति, तत्र केवलं समूहः इत्यर्थः, तृणस्य समूहः तृणविस्तरः इति अस्ति, तदेव स एव भेदः। स्त्र धातुः अस्ति खलु, स्त्र इति धातुः अस्ति, स्त्रञ् धातुः अस्ति विस्तारे, स्त्रञ् तत्र अस्ति प्रथने अस्ति, द्वृ पूर्वात् स्त्र धातु, स्त्रञ् धातु आच्छादने वि उपसर्गः भवति चेत् तस्य अर्थः भिन्नः भवति। इदानीं शृणोति वि उपसर्गे अर्थः भिन्नः भवति, वि इति उपसर्गः युज्यते न विस्तारः इत्यत्र, तेन कारणेन अर्थः भिन्नः भवति। अस्तु, मूलतः स्त्र धातोः स्त्रञ्ञाच्छादने इत्यर्थः। तर्हि अत्रापि एवमस्ति, अत्र विशेषतया किमपि नास्ति, वि स्त्र इत्यस्य स्थाने वि इति करणीयम्, अन्य सर्वं समानम्। विस्तारः इति लुण्डु, विस्तारः इति तत्र अस्ति। अन्यथा विस्तरः इति भवति, यदि प्रथमम् अर्थः नास्ति चेत् विस्तरः इति भवति, ऋतोरप् अप् प्रत्ययान्तः शब्दः। विस्तारः इति खञ् प्रत्ययान्तः शब्दः, विस्तरः इति अप् प्रत्ययान्तः शब्दः। एतादृश यदा एतयोः भेदं दर्शयतु, एतस्य अर्थभेदं दर्शयतु इत्यादिकं बहुशः परीक्षायाम् अहं दृष्टवान्, यदा मम पठनकाले यदा अस्माकम् एक क्वश्चन् पेपर् मध्ये एवं भवति स्म, अर्थभेदं दर्शयतु इति, तर्हि एकत्र विस्तारः इति ददाति, अनन्तरं विस्तरः इति ददाति, महान् अर्थभेदः भवति। एतत् सर्वम् अर्थभेदार्थं भवति, संस्थावः प्रस्तारः प्रस्तरः, विस्तारः विस्तरः इति एते सर्वे शब्दाः तत्र अर्थभेदोदाहरणानि एव। अनन्तरं किमस्ति, अशब्दे किम् इति प्रश्नः, दलप्रयोजनम्। अशब्दे इति किमर्थं, शब्दः विषयः न भवेत् इति, अशब्दे किम् इति पृष्टं, तर्हि तस्य उत्तरम् उक्तं ग्रन्थविस्तरः इति उक्तं। ग्रन्थविस्तरः इत्यत्र किं भवति, तत्र तु शब्दविषयः, ग्रन्थस्य विस्तरः इति, तर्हि तत्र ग्रन्थ तदा शब्दसम्बन्धी विषयः अस्ति, तस्मात् तत्र अयं खञ् प्रत्ययः न भवेत्। तदर्थं तत्र सूत्रे अशब्दे इति ग्रन्थविस्तरः इति अस्ति। ग्रन्थविस्तरः इत्यत्र ग्रन्थस्य शब्दानां विस्तारः इत्यर्थः, तत्र शब्दानां प्रथनं, शब्दानां विस्तारः, तस्मात् तत्र किं न भवति, तत्र अयं खञ् प्रत्ययः न भवति, तत्र ऋदोरप् इति अप् प्रत्ययः भवति, अप् प्रत्ययः भूत्वा विस्तरः इति प्रयोगः भवति, न तु विस्तारः इति, विस्तरः इति भवति। अग्रिमं सूत्रं छन्दो नाम्नि च, लघुलघुसूत्राणि सर्वाणि अत्यन्त सरलसूत्राणि, तत्र लघुलघुसूत्राणि स्र इत्यनुवर्तते, स्र इति अनुवर्तते इति उक्तं। स्र इति पूर्वं छन्दो नाम्नि च स्र इत्यनुवर्तते। विष्टारपङ्क्तिशब्दः छन्दः इति एकः छन्दसः नाम अस्ति, विष्टारपङ्क्तिः इति। विष्टारपङ्क्तिः इति छन्दसः नाम अस्ति, छन्दो नाम्नि च, अर्थात् छन्दसः यदि नाम भवति तथा स्त्र धातोः प्रयोगः वि उपसर्गपूर्वक स्त्र धातोः खञ् प्रत्ययः भवति, कस्मिन् अर्थे गम्यमाने, छन्दो नाम्नि इति उक्तं। छन्दो नाम्नि इत्युक्ते किमस्ति, यदा छन्दसः नाम इत्यर्थे छन्दो नाम्नि इति उक्तं।
छंदो नाम्नि इत्युक्ते छन्दसो नाम, छंदो नाम, छन्दसः नाम, छंदो नाम इति तस्य विग्रहवाक्यं। छन्दसः नाम, छंदो नाम, तस्मिन् छंदो नाम्नि, तस्मिन् छंदो नाम्नि इति भवति। छंदो नाम्नि इति छन्दसः नाम, अर्थः स्पष्टः जातः। तत्र एवमस्ति, सप्तम्यन्तं पदमेतत्, अनन्तरं च इति अव्ययमस्ति, स्त्र इति सिद्धान्तकौमुद्यां द्रष्टव्यमिति नास्ति, कारणं स्पष्टमस्ति, विशेषविवरणं किमपि तत्र। पश्यतु, वौ स्त्रः इति अनुवर्तते, द्विपूर्वात् स्त्रीणातेः छन्दो नाम्नि खञ्जप्रत्ययः भवति इति सूत्रम्। वृत्तम् अत्र छन्दः गृह्यते, यस्य गायत्र्यादयः विशेषाः। वैदिकछन्दांसि अत्र विषयः। वैदिकछन्दांसि अत्र अत्र उल्लेखः तस्य, कारणं लौकिकछन्दसां विषयः अत्र नास्ति अधिकतया। तत्र अस्ति, वृत्तमत्र छन्दो गृह्यते यस्य गायत्र्यादयः विशेषाः। तत्र पश्यतु, विष्टारपङ्क्तिः छन्दः, छन्दो नाम। विष्टारपङ्क्तिः इति अस्ति, विष्टार बृहती छन्दः। तर्हि विस्तार इति तत्र स्त्रिञ आचादने रूपं पश्यामः वयं। तत्र तत्र एतस्य अर्थः अपि विवरणं विग्रहवाक्यमपि दत्तमस्ति। पश्यतु, विस्तीर्यन्ते अस्मिन् अक्षराणि इति अधिकरणार्थे खञ् प्रत्ययः भवति। विस्तीर्यन्ते अस्मिन् अक्षराणि इति करणार्थे खञ्, तर्हि कर्तृभिन्नार्थः अस्ति, कर्तृभिन्नार्थे अस्ति अयं विषयः। पूर्वम् एतत्र सर्वत्र भवन्तः जानन्तु, स्मरन्तु एकवारम्। अत्र अधिकारः अस्ति कर्तृभिन्ने कारके अनन्तरं भावे च इति अधिकरणम् इति अधिकारं चलति। अत्र कर्तृभिन्नकारकः कारकमस्ति, अत्र करणकारकमस्ति, अत्र कर्ता नास्ति, करणकारकं त्र इत्यनुवर्तते। तर्हि विष्टारपङ्क्ति इत्यस्य तत्र अर्थः दत्तः। किं? विस्तीर्यन्ते, विस्तीर्यन्ते अस्मिन् अक्षराणि इति अधिकरणे खञ् इति स्पष्टः। ततः कर्मधारयः। अष्टमाध्यायस्य एकं सूत्रमपि छन्दो नाम्नि च इति सूत्रमस्ति, तदपि द्रष्टव्यं। छन्दो नाम्नि च इति एकं सूत्रं, तद् अष्टमाध्यायस्य तृतीयपादस्य समानं सूत्रमस्ति, परन्तु अर्थः भिन्नः। विपूर्वस्य स्त्रीणातेः खञन्तस्य सकारस्य षत्वं स्यात्, छन्दो नाम्नि इति षत्वं भवति। अत्र वि उपसर्गपूर्वक स्तु धातोः सकारस्य अनेन सूत्रेण षत्वं विधीयते। छन्दो नाम्नि, छन्दसः अर्थः नाम अत्र प्रतिपाद्यते चेत् इदं षत्वं भवति, अन्यथा न। अन्यथा तु पूर्वं वयं दृष्टवन्तः, किं विस्तावः इति वयं विस्तरः इति वयं दृष्टवन्तः। तत्र तु विष्टरः इति प्रयोगः नास्ति, अत्र भवति। किमर्थम्? अत्र छन्दो नाम अस्ति इति नियमः। वि उपसर्गपूर्वस्य तृणातेः खञन्तस्य किं भवति? सस्य षत्वं स्यात् छन्दो नाम्नि, छन्दसः नाम्नि इति तत्र सूत्रं तेन सह दत्तमिति उदाहरणं द्वयोः सूत्रयोः एकमेव अस्ति। तत्र एतदेव अस्ति, वि तृ अ इति भवति, वि तृ अ इति भवति। अत्र तत्र किं भवति? सकारस्य षकारादेशः भवति। वि अनन्तरं ष, सकारस्य अनेन सूत्रेण षकारादेशः विष। तर्हि सकारादेशः भवति चेत् ष्टुनाष्टुः इति तकारस्य टकारादेशः अपि भवति। तर्हि टा इति भवति, विष्टार इति, विष्टारः इति भवति, विष्टारः इति प्रयोगः भवति। विष्टारः विस्तीर्यन्ते अस्मिन् अक्षराणि इत्यधिकारे खञ् प्रत्ययः भवति चेत् विष्टारः इति भवति। विष्टारः च असौ पङ्क्तिः इति कर्मधारयसमासः। विष्टारः च असौ पङ्क्तिः
विष्टारपङ्क्तिः इति कर्मधारय समासः। विष्टारः च असौ पङ्क्तिः इति तत्र समासः भवति, कर्मधारय समासः। तदनन्तरं सुबोधातु प्रातिपदिकयोः इति प्रत्ययोः लोपः भवति। समासप्रकरणं भवन्तः स्मरन्तु। तत्र कर्मधा तत्र एवमस्ति, विष्टारः इति प्रयोगः भवति, ततः कर्मधारयः। तावदेव तत्र विवरणम् अस्ति। इदानीं पश्यन्तु, एतावदेव अस्ति। एतदेव ततः कर्मधारयः इत्युक्ते विष्टारश्च असौ पङ्क्ति इति विष्टारपङ्क्ति इति कर्मधारय समासः इति ततः समासः इति कर्मधारयः इति तावदेव। उदिग्रहः इति अग्रिमं सूत्रम्। उदिग्रहः उदिग्रहः इत्युक्ते किमस्ति? इदानीं भवन्तः एव स्वयं वक्तुं शक्नुवन्ति। उत्तुपसर्गपूर्वक ग्रहधातोः कन्यप्रत्ययः भवति इत्यर्थः। कस्मिन् अर्थे? कर्तृभिन्नकारके भावे अर्थे इति उदिग्रहः इति। उदि इति सप्तमी एकवचनं, तदनन्तरं ग्रहः इति पञ्चम्यन्तं। ग्रहधातु अस्ति। ग्रहधातु केवलं धातुपरिचयार्थम् एकवारं पश्यामः। ग्रह इति धातुः अस्ति। ग्रह उपादाने इति धातुः। ग्रह उपादाने इति गृह्णाति, गृह्णीतः, गृह्णन्ति इति रूपम् उभयपदी अस्ति। गृह्णीतः इत्यपि अस्ति। स्वरित इत् अस्ति। स्वरित इत् धातुः अस्ति। स्वरित इत् धातुः अस्ति इति कृत्वा अत्र उभयपदी अस्ति। आत्मनेपदी उभयपदी अस्ति। आत्मनेपदी अपि रूपम् अस्ति। गृह्णाति इत्यपि रूपमस्ति, गृह्णीते इत्यपि रूपमस्ति। वयं जानीमः, गृह्णाति, गृह्णीतः, गृह्णन्ति, गृह्णीते, गृह्णाति। तत्र एवमस्ति। उत्त उपसर्गः, उत्तुपसर्गपूर्वक धातुः अस्ति। उत्तुपसर्ग ग्रह धातु अनन्तरं खञ्जप्रत्ययः उद्ग्राहः इति भवति। तकारस्य जलां जश्वन्ते इति सूत्रेण जस्त्वं भवति, दकारः भवति। तर्हि उद्ग्राह इति भवति। उद्ग्राह इति भवति। तस्मात् सुप्रत्यये रुक्ते विसर्गे उद्ग्राहः इति भवति। एवमेव अग्रिमं सूत्रमस्ति, सामि मुष्टौ इति अस्ति। सामि मुष्टौ सम इदानीं स्पष्टं। सम उपसर्गपूर्वक कः धातुः अस्ति? सम उपसर्गपूर्वक पूर्वसूत्रात् तत्र अनुवृत्तिः अस्ति। ग्रहधातोः अनुवृत्तिः अस्ति। मल्लस्य संग्राहः अत्रापि एवमस्ति। अर्थात् कर्तृभिन्ने कारके भावार्थे च सम उपसर्गपूर्वक ग्रहधातोः खञ्जप्रत्ययः भवति। कस्मिन् अर्थे? मुष्टौ इत्यर्थे गम्यमाने। मुष्टौ इत्यर्थे गम्यमाने अर्थात् मुष्टि इति यदा केनापि मुष्ट्या हस्तमुष्ट्या यदा मुष्टियुद्धम् इति अस्ति खलु, मुष्टियुद्धम् इति भवति। तत्र मल्लयुद्धं यदा भवति तत्र मुष्टिं गृहीत्वा युद्धं प्रवर्तते इति मुष्टियुद्धम् इति उच्यते। तत्र मुष्टामुष्टि इति प्रयोगः अस्ति। यदा तत्र भवति, यदा रस्लिङ्ग् इति अस्ति खलु, रस्लिङ्ग् इत्यादिकं भवति, यदा तत्सर्वमेव मल्लयुद्धम्। मल्लस्य संग्राहः इति मल्लसंग्राहः। मुष्टौ किं? यदा तत्र ग्रहणं तदा हस्तेन ग्रहणं नास्ति, द्रव्यस्य ग्रहणमस्ति चेत् सङ्ग्रहः इति भवति। मल्लस्य ग्रहणमस्ति चेत् सङ्ग्राहः इति भवति। किमर्थं? तत्र मुष्ट्या ग्रहणं भवति। मुष्टिशब्दः प्रसिद्धः मर्कडमुष्टि, तद् जानन्ति भवन्तः। तर्हि एवं तत्र प्रयोगः भवति। सम उपसर्गपूर्वक किं भवति? ग्रहधातु सम उपसर्गपूर्वक ग्रहधातु संग्राहः इति। यथा पूर्वं वयं कृतवन्तः, उद्ग्राहः इव। उद्ग्राहस्य उत् इत्यस्य स्थाने
किं करणीयं? संकरणीयं, तावदेव। संग्राहः, बस्, संग्राहः, संग्राहः। एतद् पूर्णं स्टीरियोटैप् अस्ति, एतदेव अग्रे अपि अनुवर्तते। तस्मात् वयम् इदानीम् एतेन सह वयम् अत्र तिष्ठामः। एतस्य अग्रिमसूत्राणि इतोपि खञ्जप्रत्ययविधायकानि सूत्राणि सन्ति केचन, केचन न, किञ्चित् अधिकमेव अस्ति। तद् वयम् अग्रिमवर्गे शान्तिमन्त्रेण सह वयं समापयामः। अस्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु मा कश्चित्। ॐ शान्ति।